नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतपुराणान्तर्गत नमस्कारश्लोकाः। भूयो नमः सद्वृजिनच्छिदे सताम् असम्भवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानामनुमृग्यदाशुषे। नमो नमस्तेऽस्तु वृषभाय सात्वतां विदूरकाष्ठाय मुहुः निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः। यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणं लोकस्य सद्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणायच्छरणोपसादनात् सङ्गं व्युदस्योभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनो दानपरायशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमन्न विन्दन्ति विनायदर्पणं तस्मै सुभद्रश्रवसे नमो नमः। किरातहूणान्ध्रपुलिन्दपुल्कसा आभीरकङ्कायवनः खसादयः येन्ये च पापा यदुपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः। नमस्तस्मै भगवते वासुदेवाय वेधसे वपुर्ज्ञानमयं सौम्या यन्मुखाम्बुरुहासवम् तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं नतोऽस्म्यहं तच्चरणं समीयुषां भवच्छिदं स्वस्त्ययनं सुमङ्गलं यो ह्यात्ममाया विभवं स्म पर्यगात् यथा नभस्वां तमथा परे कुतः। यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विन्दन्ति तत्त्वेन तस्मै भगवते नमः। राधे राधे। एतत् फलं सर्वं श्रीकृष्णचरणारविन्दार्पणमस्तु।